श्रीमद्भगवद्गीता अथ सप्तमोऽध्यायः श्रीभगवानुवाच मया सप्तमनः पार्थ योगं युञ्जन्मदाश्रयः

मनुष्याणां सहस्रेषु कश्चिद्यतति सिद्धये यततामपि सिद्धानां कश्चिन्मं वित्ति तत्त्वतः भूमिरापोर्नलो वायुः खं मनो बुद्धिरेव च

त्युपधारय अहङ्कृत्स्नस्य जगतः प्रभवः प्रलयस्तथा मत्तः परतरन्नत् किञ्चिदस्ति धनै मयि सर्वमिदं प्रोतं सूत्रेम रसो रसोऽहमप्सु कौन्तेयप्रभास्मि शशिसूर्ययोः प्रणव सर्ववेदेषु शब्दः ख्ये पौरुषण्षु पुण्यो गन्धः पृथिव्याञ्च तेजश्च्मि विभावसौ जीवनं सर्वभू बीजं मां सर्वभूतानां विद्धिपार्थसनातनं बुद्धिर्बुद्धिमतामस्मितेजस्तेजस्विनामहम् बलं बलवतमरागविव उचित धर्म विरुद्धो भूतेषु कामोस्मि भरतर्षभ ये चैव सात्विका भावा रजसास्तमसाश्च ये मत्त एवेति तान् विद्धि नत्वहं त्रिभिर्गुणमयैर्भावैरेभिः सर्वमिदै जगत् मोहितन्नाभिजानाति मामीभ्यः परमव्ययम् दैविषा गुणमयी मम मायादुरत्यया मामी वै ुष्कृतिनो मूढाः प्रपद्यन्ते न राधमाः माययापहृतज्ञा न आसुरं भावमाश्रिताः चतुर्विधा भजन्ते मयि जना सुकृतिनोऽर्जुन उदरा उदरास्सर्व एवैति ज्ञानीत्वात्मैव मे मतम् आस्थितास्त हि युक्तात्मा मामिवृत्तमं गतिम् बहूनै जन्मनामन्ति ज्ञान लभः कामैस्तैस्तै हृताग्नं प्रपद्यन्ति निय देवताः तन् तन् नियममस्थाय यो यो यम्यन्तनुं भक्तश्रद्धयार्चितुमिच्छति ततः चलां श्रद्धां तामेव विदधाम्यहम् स तया श्रद्धया युक्तस्तस्याराधनमीहते लभते च ततः कामान् मयैव विहितान् हितान् ल्पमेधसां देवा देवयजो यन्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्नं मन्यते माम बुद्धयः परं भावमजानन्तो मा मामव्ययमनुत्तमम् नाहं प्रकाश सर्वस्य योगमायासमावृतः मूढो यन्नाभिजानाति लोको मामजमव्ययम् वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्याणि च चा भूतानि मान्तु वेदन कश्चन इच्छद्वेषत्थेन द्वन्द्वमोहीन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तपन्तगतं पापै जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ति मान् जरामरणमोक्षाय मामाश्रित्य यतान्ति ये ते ब्रह्म तद्विदुः कृत्स्नम् आध्यात्मं कर्म चाखिलम् साधिभूत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रेश्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो ॐ श्रीकृष्णार्पणम